अष्टपञ्चाशं सम्भाषणं मित्रसाहाय्यं तपनः आगतवान् आसीत् सः प्रातःकाले आगमिष्यामि इति उक्त्वा गतवान् भवान् उपविशतु इति न उक्तवान् किम् अहम् उक्तवान् तथापि सः गतवान् तस्य मुखे खेदः आसीत् सः एकं

सः आगच्छति चेत् धनं ददातु अनन्तरं दूरवाणीं कर्तुं गृहे वा तपनस्य गृहे अपि तावद्धनं दातुं समर्थाः न तेषां मध्यमस्तरीयकुटुम्बः तिस्रः भगिन्यः अपि सन्ति